श्रीमातृ नमः मोकपञ्चशति ऐदवशतकं मन्दस्मितशतकं लोनि डभटव श्लोकं न श्लोकं वर श्रीकामाक्षि मनोज्ञेतिमसार्वभौमसरणि प्रागल्भ्यमभ्येयुषी चन्द्रोयं युवराजतां कलयते चेटीधुरं चन्द्रिका चंद्रिका, सा च सुधा झरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापोऽपि निवार्यते चुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुद हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्ना रोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमम् संस्कारतो दृश्यते कामाक्ष्यास्मितब्दीधितेर्विशदि मा नैसर्गिको भासते प्राकाश्यम् परमेश्वर प्रणयिनि त्वन्मन्दहास श्रीकामाक्षि मम क्षिणोतु ममता वै यद्भीत्येव निलीयते हि मेघोदरेषु शुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कूरयन् मारद्रोहिणी पूरुषे सह भुवम् प्रेमाङ्कुरं व्यञ्जयन् आनम्रेषु जनेषु पूर्णकरुणा वैदध्यमुत्तालयन् कामाक्षि स्मितमञ्जरी तव कथं कारं मया कथ्यते सङ्क्रुद्ध कुर्वन् द्विजयि सङ्गमम् वाणीपद्धति दूरगोऽपि सततं तत्साहचर्यं वहन् अश्रान्तं पशु दुर्लभोऽपि कलयन् पत्यौ पशुनां श्रीकामाक्षि तव स्मितामृतरसः यन्दो मयि स्पन्दताम् श्रीकामाक्षि महेश्वरे निरुपमा प्रेमाङ्कुरप्रक्रमम् नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन् माधुरीं तत्तदृक्तव मन्दः समहिमा मातः कथं मानिताम् तन्मूध्ना सुरनिं न गाञ्च कलिकाम् इन्दोश्चतां निन्दति ये माधुर्यविहारमण्डप ये शैत्यमुद्राकरा ये कामाक्ष्याः सहजं गुणत्रयमिदम् पर्यायतः कुर्वताम् वाणीगुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां शुनिकर दाक्षान्तके वीक्षणे मन्दाक्षग्रहिला हि मद्युती मयूखाक्षेपदीपाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुडा द्राक्षाभवं वाक्षुमे, मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालये युर्मनः जात्या शीतलशीतलानि मधुरान् एतानि पोतानि ते गाङ्गानीव पयांसि देवि पटलान् अल्पस्मितज्योतिषाम् एनः पङ्ख परम्परा मलिनीताम् एकाम्रनाथ प्रिये प्रज्ञानात् सुतरां प्रक्षालयन्तु क्षणात्